परमात्मा च मुक्तानां परमाङ्गतेः अव्ययः पुरुषजाक्षेत्योऽक्षरेव च योगो योगविदानेता प्रधानपुरुषेश्वरः नरसिंह श्रीवान् केशवपुरुषोत्तमः सर्वशर्वनाथभूतानिर्दयाः सम्भवो भावनवरदा प्रभो प्रभुरीश्वरः स्वयं भूषवरादितो पुष्पराशो भानुना अनादिनोदा विधाता तलत्मः अप्रमेयो ऋषिकेशो पदपराभो मरुप्रभो विश्वकर्मा मनुसृष्टा सर्वदुरः अग्राह्य शाश्वत कृष्ण लोहिताजुदा प्रबोधराम पवित्रं मंगलंबरम ईशाद प्राणो ज्येष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनाः ईश्वरे विक्रमे धर्मे मेधा विक्रम क्रमः अनुतमोदरादृश कृतज्ञ कृतरात्मवान् सुरेश चरणजर्भ विशरेदा प्रजा भवः अह संवत्सर व्याल प्रत्यय सर्वदर्शनाः अज सर्वेश्वर सिद्धि सिद्धि सर्वादि अच्युतः वृषा कपिर अमेयात्मा सर्वयोगनिजुदाः वसुर समना सत्य समात्मा समदतमः अमोघ पुण्डरीकाश वृषा कर्मा वृषा कृतेः रुद्रो बहुशिरा बभुर विश्वयोनि सुचश्रवाः अमृत शाश्वतस्थानुराहुमातपाः सर्वजनविजलविदाः वेदो वेद वेदव्यंग वेदांग वेदवित्कवैः लोकादक्षरादक्ष धर्मादक्षरात्मा चतुर्व्यंह चतुर्तुरंश चतुर्भुजाः ब्राजिष्णर्भुजभूता सहेष्ण जगाचर्याः अनयो विजरा विश्वयोनिवृजुलोः उभेन्द्र वाम प्राणुदाः तेन्द्र संग्रहोदात्मायुधाः वैद्य वैद्यसदा योगी वीराः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलाः महाविदुर महावीर्यो महाशक्तिर महादिदृग सत्य सत्यदा प्रणाः अभिप्राय प्रिया हर्य पुरत्प्रीतिरोजनाः रुदनुदाः अनन्तोदभोगासुयानैक जागृत निवर्जितामर्जिताः स्वशिवसुरयेः हरोदेविटलेशकरे विक्रमजिदाजना शब्दादिग शब्द शरीकर अक्रमविष्णुराः वित्ततमो वित्तमो विन्यष्णवर्गदाः उत्तरादशा वीरानन्दरूपानन्दजुराजुराजुरस्वरजुराजुराजुष अनारधिर्वज्राङ्गदहे जनर भीमा भीमा बिलाधारनिर्वज्राः द्विजरिपदाचार पर्णभप्नुदाः प्रमाणं प्राणरयं प्राणवृत्नुदाः तत्त्वं तत्त्वविदयाजन्वदासुर भूर्वजुरारुजनोदा यज्ञौजना यज्ञाङ्गो यद्वना यज्ञौर्यमानयं जात्वयो निसञ्जातो वैखानसामगायराः देवकीरन्दरजा शिरिजावरा शङ्कवृन्दरिजारङ्गधरहारधाङ्गवाणिजर्वजर्वराः सर्वप्रणा श्री सत्यनारायणे तेराभ्यो नमः।